नीतः सुग्रीवमैत्रीं तदनु हनुमता दुन्दुभे कायमुच्चैः क्षिप्त्वाङ्गुष्ठेन भूयो लुलुवित युगपत्पत्रिणा सप्तसालान् हत्वा सुग्रीवघादोद्यतम् अतुलबलं वालिनं व्याजवृत्त्या वर्षावेलामणैषीः विरहतरलितः त्वं मदङ्गाश्रमान्ते सुग्रीवेणानुजोक्त्या सभयमभियता व्यूहितां वाहिनीं तां ऋक्षाणां वीक्ष्य दिक्षु द्रुतमत दैतामार्गणायावनम्रां सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरभि तदा त्वत्प्रिया सप्रयासैः त्वद्वार्ता कर्णनोद्यद्गरुदुरुजवसम्पादि सम्पादिवाक्यप्रोतीर्णानोदिरन्दर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयं प्रक्षुद्योद्यानमक्षक्षवणचनरनः सोढबन्धो दशास्यं दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते। त्वं सुग्रीवाङ्गदादि प्रबलकपिचमूचक्र विक्रान्तभूमि चक्रो विक्रम्य पारे जलति निशिचरेन्द्रानुजा श्रीयमानः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना पात्यरोषप्रास्ताग्नेयास्त्रतेजः त्रसदुदधिगिरा लब्धवान् मध्यमार्गं कीशैराशान्तरोपाहृत गिरिनिगरैः सेतुमाधाप्ययातो यातुन्यामद्य दंशानकशिखरिशिला सालसस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगान्नागास्त्रबद्धः पतकपदिगरुन् मारुतैर्मोचितो भूः सौमित्रिस्तत्र शक्तिप्रहृतिगलदसुर्वातजानीतशैलग्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनं मेघनादं मायाक्षोभेषु वैभीषणवचनहृतस्तम्भन कुम्भकर्णं सम्प्राप्तं कम्पितोर्वीतलम् अखिलचमूभक्षिणं वक्षिणोस्त्वं गृह्णन् जम्भारि सम्प्रेषितरथकवचो रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गलदधिम् अबलाम् अग्निशुद्धां प्रगृह्णन् देवश्रेणीवरो जीवितसमरमृतैः अक्षतैरिक्षसङ्घैः लङ्का भद्रा च साकं निजनगरमगाः सप्रियपुष्पकेन प्रीतो दिव्याभिषेकैः अयुतसमधिकान् वत्सरान् पर्यरंसीः मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीम् अभ्यहासीः शत्रुघ्नेनार्तयित्वा लवणनिशिचरं प्रार्थय शूद्रपाशं तावत् वाल्मीकिगेहे कृतवसतिरुपासूत सीतासुतौ ते वाल्मीकेः त्वत्सुदोद्गापित मधुरकृतेराज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामे क्षितिमविशदसौ त्वं च कालातीतो भूः हेदो सौमित्रिघाति स्वयमत सरयूमग्ननिःशेषभृत्यैः साकं नाकं प्रयातो निजपदमगमो देव वैकुण्ठमाद्यं सोऽयं मत्यावतारः तव खलु नियतं। मर्त्यशिक्षार्थमेवं विश्लेषार्तिर्निरागः त्यजनमपि भवेत् कामधर्मादिशक्त्या। नो चेत् स्वात्मानुभूतेः क्वनु तव मनसो विक्रिया चक्रपाणे। सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनो व्याधितापान्। सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनो व्याधितापान्। सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनो व्याधितापान्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय।